कल्याणवृष्टिस्तोत्रम् कल्याणवृष्टिभिर्युवामृतपूरिताभिर्लक्ष्मी स्वयंवरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले न कारि किं मनसि भक्तिमतां जनानाम् एतावदेव जननी स्पृहणीयमास्ते त्वद्वन्दनेषु सलीलस्थगिते च नेत्रे सान्निध्यम् उद्यत अरुणायतसोदरस्य त्वद्विग्रहस्य सुदया परया प्लुतस्य इषित्वभावकलुषाः कति नाम सन्ति ब्रह्मादयः प्रतियुगं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत् प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षं कन्दर्पभावसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणेर्भुवनत्रयेषु ऋङ्कारमेव तव नाम गृणन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे यत्संस्मृतौ यमभटादिभयं विहाय दिव्यन्ति नन्दनवने स लोकपालैः अन्तःपुरामधिगलं परिपूर्यमाणः क्रूरः कथं नु भविता गरलस्य वेगः आश्वासनाय किल मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहयोः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च वसुधां महन्तीं ददाति कल्पद्रुमै अभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि माम् अनाथम् त्वयैव भक्तिभरितं त्वयि दत्तदृष्टिम् अन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवी मनसा वचसा स्मरामि त्वामेव नौमि शरणं जगति त्वमेव लक्ष्येषु सत्स्वपपितवाक्षिविलोकनानाम् आलोकय त्रिपुरसुन्दरि मां कथञ्चित् नूनं मयापि सदृशं करुणैकपात्रं जातो जनिष्यति जनो न च जायते च ह्रीं ह्रीं इति प्रतिदिनं जपतां जनानाम् किं नाम दुर्लभमिह त्रिपुराधिवासे मालाकिरीटमदवारणमाननीयां स्थांसेवते मधुमति स्वयमेव लक्ष्मेः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानकुशलानि सरोरुहाक्षी त्वद्वन्दनानि दुरितौ गहरोद्यतानि मामेव मातरनिशं कलयन्तु नान्यं कल्पोपसंहरणकल्पितताण्डवस्य देवस्य खण्डपरशोः परमेश्वरस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा
सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कशोणं भास्वत्किरीटम् अमृतांशुकलावतंसं मध्ये त्रिकोणमुदितं परमामृतार्द्रम् ऋङ्कारमेव तव धाम तदेव रूपं त्वन्नाम सुन्दरि सरोजनिवासमूले त्वत्तेजसा परिणतं व्यदाधिभूतं सौख्यं तनोति सरसीरुहसंभवादे ऋङ्कारत्रयसंपुटेन महता मन्त्रेण सन्दीपितं स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् तस्चक्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः इति श्रीमच्छङ्कराचार्यविरचितं कल्याणवृष्टिस्तोत्रं सम्पूर्णम्।